ईशान्ये दिशाञ्जपदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः स्वस्मिञ्जराय दशीमदे अदीनां पदये नमो नमो बभ्रशाय ख्यातनीनां पदये नमो नमो हरिकेशायोपवेदिने दुष्टानां पदये नमो नमो भवस्येत्ते जगतां पदये नमो नमो रथाय तथा विनेक्षेत्राणां पदये नमो नमः सुहृदायहञ्जायवनानां पदये नमो नमो रोहितायस्तपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वानिशाय कक्षाणां पदये नमो नमो भवन्तये वारिवस्कृतायोषधीनां पदये नमो नमो उच्छेर्घोषाय क्रन्दयथे पक्षीणां पदये नमो नमः रसवीथाय यथामदे सप्मनां पदये नमः नमः सहमानाय निख्यादिना आभ्यादिनीनां पदये नमो नमः कर्मभाय ऋषङ्गिरे तेनानां पदये नमो नमो ऋषङ्गिरशतिपदे अक्षराणां पदये नमो नमो वन्दते परिवन्दते स्थायुनां पदये नमो नमो निचेरवे परिशरायारण्यानां पदये नमो नमः श्रीखाविभ्यो जिगागन्धस्थावष्टदां पदये नमो नमः स्मभ्यो रक्षं जनभ्यः प्रगृह्णानां पदये नमो नमो पुण्येशने गिरिजनाय ग्रन्थानां पदये नमो नमः शिशुमुभ्यो दन्वारेभ्यस्तमो नमो नमः आदन्वारेभ्यः प्रतिदारेभ्यस्तमो नमो नमः आच्छभ्यो विद्मदभ्यस्तमो नमो नमः भ्यो विच्छभ्यस्तमो नमो नमः आसीनेभ्यः शयानेभ्यस्तमो नमो नमः भोक्षो जाग्रभ्यस्तमो नमो नमः तिष्ठभ्यो धावभ्यस्तमो नमो नमो समाभ्यः सभावद्भ्यस्तमो नमो नमो स्तेभ्यो अस्मद्भ्यस्तमो नमो नमः समाभ्यादनेभ्यः द्विषन्देभ्यस्तमो नमो नमः मनाभ्यस्तगानं हरिभ्यस्तमो नमो नमः तस्येभ्यो उत्तमभ्यस्तमो नमो नमो दानेभ्यः राधवृद्धस्तमो नमो नमो गणेभ्यो गणपतिभ्यस्तमो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तमो नमो नमो महभ्यः चुल्लकेभ्यस्तमो नमो नमो रथभ्यो हृदेभ्यस्तमो नमो नमो हृदेभ्यो ग्रहभ्यस्तमो नमो नमः सेनाभ्यः सेनाभ्यस्तमो नमो नमः क्षत्रभ्यः संग्रहीतृभ्यस्तमो नमो नमः सक्षभ्यो नकारेभ्यस्तमो नमो नमः कुलालेभ्यः कर्मारेभ्यस्तमो नमो नमः पुण्यश्रेणेभ्यो विषादेभ्यस्तमो नमो नमः शुभ्यो तन्मगभ्यस्तमो नमो नमः मृगयेभ्यः गणेभ्यस्तमो नमो नमः भक्भ्यस्तमभ्यस्तमो नमो नमः नमोस्ताय नमस्ताय नमश्चर्माय नमोदये नमो नीलक्षेमाय दाशदिगन्धाय नमः कमर्दने लक्ष्मीकाय सहस्राक्षाय नमोदन्वने लोकेशाय सर्वेशाय नमो विष्णुवाय जयसमदे नमो हस्ताय नमोमनाय नमो हृदये नमर्षीयसे नमो विद्धाय नमोधने नमो क्रियाज प्रथमाय नमः आश्वेषणाय नमस्ते क्रियाज दीक्षाय नमो ऊर्ध्वाय वत्सल्याय नमः श्रोतस्याय दीक्षाय ये फोन रेश्म्याय नमो वास्तव्याय वास्तवाय परं परं शिवदनाय नमस्ते प्रधरणाय क्षोत्तरणाय नमस्ते धैर्याय न्याय प्रवक्षाय नमस्ते तमस्तये नमस्ते जगेश्याय नमस्ते जगेश्याय नमस्ते हरिज्ञाय नमस्ते सूर्याय भगवानाय विष्णवे देवानागं हृदये ध्यानमुच्यन् नमः
నమామి వంకేభ్యః येषां पुरुषाणां येषां रुद्रस्य भेजते दयानां नृदेवते समशत्युपदे जोष्पदे विश्वं